ॐ गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ गङ्गणपतये नमः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुः गणाध्यक्षो फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बः स्कन्दपूर्वजः। षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। ॐ अस्य कामाख्या सहस्रनामस्य श्रीस्वामी निखिलेश्वरानन्द भूतनाथ दिव्यचेतनानन्द ऋषयः नानाविधिच्छन्दासि श्रीकामाख्या देवता। त्रीं बीजं क्लीं शक्तिः मा कामाख्या प्रसादेन सर्वसिद्धिप्राप्त्यर्थे पाठे जपे विनियोगः। करन्यास। ॐ त्रां अङ्गुष्ठाभ्यां नमः। ॐ त्रुं मध्यमाभ्यां वषट्। ॐ त्रौं कनिष्ठिकाभ्यां वौषट्। ॐ त्रीं तर्जनीभ्यां स्वाहा। ॐ त्रैं अनामिकाभ्यां हुं। ॐ त्रः करतल करपुष्ठाभ्यां फट्। हृदयादिन्यास। ॐ त्रां हृदयायै नमः। ॐ त्रीं शिरसे स्वाहा। ॐ त्रुं शिखायै वषट्। ॐ त्रैं कवचायै हुं। ॐ त्रौं नेत्रत्रयाय वौषट्। ॐ त्रः अस्त्राय फट्। ऋषयादिन्यास। ॐ श्रीनिखिलेश्वरानन्द भूतनाथ दिव्यचेतनानन्द ऋषयै नमः शिरसि। नानाविधिच्छन्दासि नमः मुखे। श्रीकामाख्या देवतायै नमः हृदि। त्रीं बीजाय नमः गुह्ये। क्लीं शक्त्यै नमः पादौ। विनियोगाय नमः सर्वाङ्गे। मानसोपचारैः सम्पूजयेत्। ॐ लं पृथिव्यात्मकं गन्धं कल्पयामि नमः। ॐ हं आकाशात्मकं पुष्पं कल्पयामि नमः। ॐ यं वायव्यात्मकं धूपं कल्पयामि नमः। ॐ रं तैजसात्मकं दीपं कल्पयामि नमः। ॐ वं अमृतात्मकं नैवेद्यं कल्पयामि नमः। ॐ सं सर्वात्मकं ताम्बूलं सर्वोपचारान् कल्पयामि नमः। ध्यानं। रविशशियुक्तवर्णा कुङ्कुमापीतवर्णा माणिक्कनकविचित्रा लोलजिह्वा त्रिनेत्रा अभयवरदहस्ता साक्ष्यसूत्रप्रहस्ता प्रणतसुरनरेशा सिद्धकामेश्वरी सा अरुणकमलसंस्था रक्तपद्मासनस्था नवतरुणशरीरा मुक्तकेशी सुहारा शवहृदि पृथुतुङ्गा स्वाहिन्। युग्मां मनोज्ञा शशिविसमवक्त्रा सर्वकामेश्वरी सा। कामाख्या सहस्रनामावलिः। त्रीं कामाख्यायै नमः। त्रीं कामप्रियायै नमः। त्रीं कामरतायै नमः। त्रीं कामिन्यै नमः। त्रीं काम्यायै नमः। त्रीं कामुकायै नमः। त्रीं कामचारिण्यै नमः। त्रीं कामप्रियायै नमः। त्रीं कामायै नमः। त्रीं कामस्वरूपिण्यै नमः। त्रीं कामबीजस्थायै नमः। त्रीं कामपीठनिवासिन्यै नमः। त्रीं कामदायै नमः। त्रीं कामहायै नमः। त्रीं कामदात्रै नमः। त्रीं कामेश्यै नमः। त्रीं कामवन्दितायै नमः। त्रीं कामेश्वर्यै नमः। त्रीं कामदेवपूजितायै नमः। त्रीं कामजीवदायिन्यै नमः। त्रीं काममध्यस्थितायै नमः। त्रीं कामेश्वरप्रियायै नमः। त्रीं कामेश्वरवल्लभायै नमः। त्रीं कामयोन्यै नमः। त्रीं कामाकर्षिण्यै नमः। त्रीं कामदम्भनाशिन्यै नमः। त्रीं कामरूपायै नमः। त्रीं कामरत्यै नमः। त्रीं कामनिवासायै नमः। त्रीं कामिकायै नमः। त्रीं क्रियायै नमः। त्रीं कीर्त्यै नमः। त्रीं कृत्तिकायै नमः। त्रीं कामपत्न्यै नमः। त्रीं काम्यचारायै नमः। त्रीं कामाचारविहारिण्यै नमः। त्रीं कौशिकायै नमः। त्रीं कालप्रियायै नमः। त्रीं कमलायै नमः। त्रीं कालकामिन्यै नमः। त्रीं कमलायै नमः। त्रीं कमलस्थायै नमः। त्रीं कलावत्यै नमः। त्रीं कुलिनायै नमः। त्रीं कुटिलायै नमः। त्रीं कान्तायै नमः। त्रीं कोकिलायै नमः। त्रीं कपालिन्यै नमः। त्रीं काल्यै नमः। त्रीं कालिकायै नमः। त्रीं केशिन्यै नमः। त्रीं कुशावर्त्यायै नमः। त्रीं कौशाम्भ्यै नमः। त्रीं केशवप्रियायै नमः। त्रीं काश्यै नमः। त्रीं कुण्डपद्मायै नमः। त्रीं कुमुदिन्यै नमः। त्रीं कुलायै नमः। त्रीं कुसुम्भ्यै नमः। त्रीं कुसुमाकरायै नमः। त्रीं काञ्च्यै नमः। त्रीं कनकशोभाढ्यायै नमः। त्रीं कणकिङ्किणिकाकठ्यै नमः। त्रीं कठोरकरणायै नमः। त्रीं काष्ठायै नमः। त्रीं कौमुद्यिन्यै नमः। त्रीं कुण्डवत्यै नमः। त्रीं कपर्धिन्यै नमः। त्रीं कपटिन्यै नमः। त्रीं कुम्भस्तन्यै नमः। त्रीं कलायै नमः। त्रीं कदल्यै नमः। त्रीं कुशशायिन्यै नमः। त्रीं कुशवासिन्यै नमः। त्रीं कुशवर्तिन्यै नमः। त्रीं कुपितायै नमः। त्रीं कठोरस्थायै नमः। त्रीं कङ्काल्यै नमः। त्रीं कन्दलाल्यायै नमः। त्रीं कपालवासिन्यै नमः। त्रीं कठिन्यै नमः। त्रीं कुमार्यै नमः। त्रीं कम्पमानशिरोरुहायै नमः। त्रीं कादम्बर्यै नमः। त्रीं कदम्बस्थायै नमः। त्रीं कुटुम्बिन्यै नमः। त्रीं क्रतवे नमः। त्रीं कात्यायन्यै नमः। त्रीं कृतिकायै नमः। त्रीं कार्तिक्यै नमः। त्रीं कुलेश्वर्यै नमः। त्रीं कुलवस्थ्यै नमः। त्रीं कुलाचारपरायणायै नमः। त्रीं कुलकर्मसुरत्यायै नमः। त्रीं कुलाचारप्रवर्धिन्यै नमः। त्रीं कीर्तिप्रियायै नमः। त्रीं कचटतपवर्णनिकायै नमः। त्रीं कीर्त्यायै नमः। त्रीं कीर्तिविवर्धिन्यै नमः। त्रीं खरस्थायै नमः। त्रीं खङ्गहस्तायै नमः। त्रीं खङ्गरतायै नमः। त्रीं खङ्गिन्यै नमः। त्रीं कर्फरप्रियायै नमः। त्रीं महाकालसङ्काशायै नमः। त्रीं मातङ्ग्यै नमः। त्रीं सर्वसम्पत्तिजनन्यै नमः। त्रीं सवल्यै नमः। त्रीं बगलस्थायै नमः। त्रीं बलाधिकायै नमः। त्रीं खट्वाङ्गधारिण्यै नमः। त्रीं गङ्गायै नमः। त्रीं गोमत्यै नमः। त्रीं गोदावर्यै नमः। त्रीं गौर्यै नमः। त्रीं गगनगायै नमः। त्रीं गारुढ्यै नमः। त्रीं गरुडध्वजायै नमः। त्रीं गीतायै नमः। त्रीं गीतप्रियायै नमः। त्रीं घनस्तन्यै नमः। त्रीं घनरुच्यै नमः। त्रीं घननिस्वानायै नमः। त्रीं घण्टानादप्रियायै नमः। त्रीं घण्टायै नमः। त्रीं घोटायै नमः। त्रीं घोररूपायै नमः। त्रीं घोरायै नमः। त्रीं घृतप्रीत्यै नमः। त्रीं घृताञ्जन्यै नमः। त्रीं घृताच्यै नमः। त्रीं घृतवृष्ट्यै नमः। त्रीं घातकर्यै नमः। त्रीं चकोर्यै नमः। त्रीं चामुण्डायै नमः। त्रीं चण्डिकायै नमः। त्रीं चञ्चुषिचत्यायै नमः। त्रीं चातुर्वर्णयम्यै नमः। त्रीं चित्तायै नमः। त्रीं चेतश्चर्यै नमः। त्रीं चेतनायै नमः। त्रीं चिरञ्जीविन्यै नमः। त्रीं चिन्तायै नमः। त्रीं छलप्रीत्यै नमः। त्रीं छिन्नायै नमः। त्रीं छायायै नमः। त्रीं छिन्नमस्तायै नमः। त्रीं जङ्गमप्रियायै नमः। त्रीं जप्यायै नमः। त्रीं जगजनन्यै नमः। त्रीं जपायै नमः। त्रीं जपत्यै नमः। त्रीं जपाहायै नमः। त्रीं जरत्कारवे नमः। त्रीं जगश्चोभाकर्यै नमः। त्रीं जालनाशिन्यै नमः। त्रीं जगत्क्षोभकर्यै नमः। त्रीं जीवायै नमः। त्रीं जननिग्रहवासिन्यै नमः। त्रीं जलजायै नमः। त्रीं जलमुक्तायै नमः। त्रीं टङ्कारस्थायै नमः। त्रीं टङ्कनादसन्तुष्ट्यायै नमः। त्रीं टङ्कनादप्रियायै नमः। त्रीं टङ्ककर्यै नमः। त्रीं टङ्कारकरणांसायै नमः। त्रीं टिण्टिरवसनावृत्यै नमः। त्रीं डाकिन्यै नमः। त्रीं डामर्यै नमः। त्रीं टिण्टिमध्वनिनादिन्यै नमः। त्रीं डकारनिस्वन्यै नमः, त्रीं विद्यायै नमः, त्रीं अनल्पाद्यायै नमः, त्रीं अणिमासिद्धिदायिन्यै नमः, त्रीं इन्द्रायै नमः, त्रीं इन्द्राक्ष्यै नमः, त्रीं इन्द्रवज्रायै नमः, त्रीं इन्द्रवदोक्षण्यै नमः, त्रीं इलायै नमः, त्रीं ईश्वरेश्वरवल्लभायै नमः, त्रीं भेदायै नमः, त्रीं उमायै नमः, त्रीं गुणान्वितायै नमः, त्रीं येलायै नमः, त्रीं येङ्कारविदायै नमः, त्रीं ओंकरायै नमः, त्रीं ॐ फट्मन्त्रायै नमः, त्रीं ओंकारमध्यस्थितायै नमः, त्रीं प्रणवायै नमः, त्रीं प्रणवजाप्यसन्तुष्टायै नमः, त्रीं प्रणवोच्चारभाक्यै नमः, त्रीं ह्रीङ्काररूपायै नमः, त्रीं ह्रीङ्कार्यै नमः, त्रीं वाग्बीजाक्षरभूषणायै नमः, त्रीं ह्रलेखायै नमः, त्रीं सिद्धियोगायै नमः, त्रीं हृत्पद्मासनसंस्थितायै नमः, त्रीं बीजायै नमः, त्रीं नेत्रहृदयायै नमः, त्रीं ह्रीं बीजायै नमः, त्रीं भुवनेश्वर्यै नमः, त्रीं क्लिङ्कामराजायै नमः, त्रीं क्लिन्नायै नमः, त्रीं चतुर्वर्गफलप्रदायै नमः, त्रीं क्लिं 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 रूपिकायै नमः, त्रीं तुलजायै नमः, त्रीं त्वरितायै नमः, त्रीं ज्वरहारायै नमः, त्रीं तारायै नमः, त्रीं तारकेश्यै नमः, त्रीं तीव्रायै नमः, त्रीं तीव्रपराक्रमायै नमः, त्रीं तिलकृत्तारकाधिशेखरायै नमः, त्रीं तिलपुष्पप्रियायै नमः, त्रीं तन्त्रवत्यै नमः, त्रीं त्रिशावत्यै नमः, त्रीं तन्त्रायै नमः, त्रीं तन्त्रस्वरूपिण्यै नमः, त्रीं तन्त्रसिद्धिप्रदायिन्यै नमः, त्रीं तन्त्राचारसन्तुष्टायै नमः, त्रीं तन्त्राचार्यायै नमः, त्रीं तन्त्रसाधकरक्षिकायै नमः, त्रीं तन्त्रसाधकशत्रुभक्षिण्यै नमः, त्रीं तन्त्रतत्त्वरूपायै नमः, त्रीं तन्त्रकायै नमः, त्रीं तन्त्रविग्रहायै नमः, त्रीं वरदानतत्परायै नमः, त्रीं वरदानप्रियायै नमः, त्रीं वरदानप्रदानेन सन्तुष्ट्यायै नमः, त्रीं तपोरूपायै नमः, त्रीं तत्त्वदात्र्यै नमः, त्रीं दण्डिन्यै नमः, त्रीं दरिद्र्यायै नमः, त्रीं दीनवत्सलायै नमः, त्रीं दीनवत्सलप्रियायै नमः, त्रीं देवायै नमः, त्रीं देववधुवे नमः, त्रीं दामिन्यै नमः, त्रीं देवभूषणायै नमः, त्रीं दाडिम्मस्तन्यै नमः, त्रीं देवमूर्तिकरायै नमः, त्रीं दैत्यविदारिण्यै नमः, त्रीं देवतानिलयायै नमः, त्रीं दम्पत्यै नमः, त्रीं देवताम्यै नमः, त्रीं दोषायै नमः, त्रीं दोषहरायै नमः, त्रीं दोषकारिण्यै नमः, त्रीं दुर्गायै नमः, त्रीं दुर्गात्रिशमन्यै नमः, त्रीं दुर्गाम्यायै नमः, त्रीं दुर्गवासिन्यै नमः, त्रीं दुर्गन्धनाशिन्यै नमः, त्रीं दुर्गस्थायै नमः, त्रीं वरदात्र्यै नमः, त्रीं दरित्र्यै नमः, त्रीं धर्मायै नमः, त्रीं अधर्मायै नमः, त्रीं धर्मदायै नमः, त्रीं धीरमानसायै नमः, त्रीं धनुर्धरायै नमः, त्रीं धूमालयायै नमः, त्रीं धूम्रपानायै नमः, त्रीं धूमलायै नमः। त्रीं धूम्रमोदिन्यै नमः। त्रीं धर्मज्ञायै नमः। त्रीं धामर्यै नमः। त्रीं धात्र्यै नमः। त्रीं धीरायै नमः। त्रीं धीरतरायै नमः। त्रीं धीरसिद्धिप्रदायिन्यै नमः। त्रीं धन्वन्तर्यै नमः। त्रीं निर्मलायै नमः। त्रीं निगमाधारायै नमः। त्रीं निवर्णायै नमः। त्रीं निर्लोभायै नमः। त्रीं निर्गुणायै नमः। त्रीं नीलग्रीवायै नमः। त्रीं पताकायै नमः। त्रीं पत्न्यै नमः। त्रीं पुष्प्यै नमः। त्रीं पोषिकायै नमः। त्रीं परशुधारिण्यै नमः। त्रीं पाशिन्यै नमः। त्रीं पापघ्न्यै नमः। त्रीं पतिपत्न्यै नमः। त्रीं पूर्णायै नमः। त्रीं पूर्णमनोरथायै नमः। त्रीं पूर्णमृतायै नमः। त्रीं पञ्चमायै नमः। त्रीं पञ्चयज्ञायै नमः। त्रीं पञ्चप्रेतासनायै नमः। त्रीं फलिन्यै नमः। त्रीं फलदात्र्यै नमः। त्रीं फलश्रियै नमः। त्रीं फलभूषण्यै नमः। त्रीं फुत्कारकारिण्यै नमः। त्रीं बालायै नमः। त्रीं बालमायायै नमः। त्रीं बलारत्यै नमः। त्रीं वेणुवाद्यायै नमः। त्रीं वेणुवादनप्रियायै नमः। त्रीं विद्याप्रदायै नमः। त्रीं वीणायै नमः। त्रीं वीणावादनतत्परायै नमः। त्रीं विनोदिन्यै नमः। त्रीं विनोदस्थायै नमः। त्रीं वैद्यचिकित्सायै नमः। त्रीं विवशायै नमः। त्रीं विजयायै नमः। त्रीं विजयप्रदायिन्यै नमः। त्रीं वन्ध्यायै नमः। त्रीं भरुण्डायै नमः। त्रीं भगसर्पिण्यै नमः। त्रीं भगायै नमः। त्रीं भोगदात्र्यै नमः। त्रीं महियै नमः। त्रीं मतङ्गस्थायै नमः। त्रीं माधव्यै नमः। त्रीं मधुमर्तिन्यै नमः। त्रीं मोदायै नमः। त्रीं मोदकर्यै नमः। त्रीं मेधायै नमः। त्रीं मद्यपायै नमः। त्रीं मोदिन्यै नमः। त्रीं मैथुनोद्यतायै नमः। त्रीं महेश्वर्यै नमः। त्रीं महेश्वरवल्लभायै नमः। त्रीं महेश्वरम्यै नमः। त्रीं मथुरायै नमः। त्रीं मोक्षदायै नमः। त्रीं मुण्डमालायै नमः। त्रीं मालायै नमः। त्रीं मातङ्गिन्यै नमः। त्रीं मातङ्ग्यै नमः। त्रीं मातङ्गतनयायै नमः। त्रीं मधुस्रवायै नमः। त्रीं मधुरसायै नमः। त्रीं घोरायै नमः। त्रीं गदिन्यै नमः। त्रीं शूलिन्यै नमः। त्रीं भुशुण्ड्यै नमः। त्रीं चापिन्यै नमः। त्रीं वाणायै नमः। त्रीं जयिन्यै नमः। त्रीं जययुक्तायै नमः। त्रीं जयदायै नमः। त्रीं जृम्भिन्यै नमः। त्रीं स्त्राविण्यै नमः। त्रीं द्राविण्यै नमः। त्रीं विद्यावासिन्यै नमः। त्रीं ज्योतिर्भूतायै नमः। त्रीं ज्वालायै नमः। त्रीं ज्वालावत्यै नमः। त्रीं क्षमायै नमः। त्रीं धृत्यै नमः। त्रीं स्मृत्यै नमः। त्रीं मेधायै नमः। त्रीं यमग्न्यै नमः। त्रीं यमकल्पायै नमः। त्रीं यज्ञायै नमः। त्रीं यज्ञयजुर्यक्ष्यै नमः। त्रीं यक्षिण्यै नमः। त्रीं यक्षजनन्यै नमः। त्रीं यज्ञसूत्रप्रदायै नमः। त्रीं यज्ञकर्मकारिण्यै नमः। त्रीं यशस्विन्यै नमः। त्रीं रमायै नमः। त्रीं रणायै नमः। त्रीं रणचण्डिकायै नमः, त्रीं रणप्रियायै नमः, त्रीं रणोद्यतायै नमः, त्रीं रणनादप्रियायै नमः, त्रीं रणविजयप्रदायिन्यै नमः, त्रीं रजोवत्यै नमः, त्रीं रजशिचत्रायै नमः, त्रीं रञ्जन्यै नमः, त्रीं राज्ञै नमः, त्रीं राज्यदायै नमः, त्रीं राज्यवर्धिन्यै नमः, त्रीं राजवत्यै नमः, त्रीं राजनीतिस्थितायै नमः, त्रीं रमणीयायै नमः, त्रीं रत्यै नमः, त्रीं रोगकारिण्यै नमः, त्रीं रोगहारिण्यै नमः, त्रीं रङ्गायै नमः, त्रीं रङ्गप्रियायै नमः, त्रीं रङ्गावत्यै नमः, त्रीं रागायै नमः, त्रीं रक्तचर्मधरायै नमः, त्रीं रङ्गस्थायै नमः, त्रीं रङ्गवाहिन्यै नमः, त्रीं रम्भाफलप्रीत्यै नमः, त्रीं शङ्खिन्यै नमः, त्रीं शङ्खवलयायै नमः, त्रीं शङ्खायुध्यायै नमः, त्रीं शङ्खनादप्रियायै नमः, त्रीं शङ्खमालावत्यै नमः, त्रीं शङ्खपात्रे नमः, त्रीं शम्भवे नमः, त्रीं शश्यै नमः, त्रीं शबर्यै नमः, त्रीं शरासिन्यै नमः, त्रीं शवायै नमः, त्रीं श्यामाङ्ग्यै नमः, त्रीं श्यामलोचनायै नमः, त्रीं शमशानस्थायै नमः, त्रीं शमशानमहासन्तुष्टायै नमः, त्रीं शमशानाय नमः, त्रीं शेषायै नमः, त्रीं शेषाख्यायै नमः, त्रीं शेषशायिन्यै नमः, त्रीं सदाशिवायै नमः, त्रीं शाङ्कर्यै नमः, त्रीं शिवायै नमः, त्रीं शवशायिन्यै नमः, त्रीं शवकुण्डल्यै नमः, त्रीं शवमालायै नमः, त्रीं शावाकृत्यै नमः, त्रीं साध्व्यै नमः, त्रीं सिद्धिप्रदात्र्यै नमः, त्रीं सिद्धायै नमः, त्रीं सिद्धसरस्वत्यै नमः, त्रीं सन्ततिप्रदायै नमः, त्रीं सपत्यै नमः, त्रीं सुधायै नमः, त्रीं सम्मोहनायै नमः, त्रीं सावित्र्यै नमः, त्रीं सत्यै नमः, त्रीं हंस्यै नमः, त्रीं हंसगत्यै नमः, त्रीं हंसोज्ज्वलनेत्रयुक्तायै नमः, त्रीं हलिन्यै नमः, त्रीं हालिन्यै नमः, त्रीं हलायै नमः, त्रीं श्रियै नमः, त्रीं होत्र्यै नमः, त्रीं होलिकायै नमः, त्रीं होमायै नमः, त्रीं होमहविर्हव्यै नमः, त्रीं हरिण्यै नमः, त्रीं हरिणिनेत्रायै नमः, त्रीं हिमाचलनिवासिन्यै नमः, त्रीं लम्बोदर्यै नमः, त्रीं लम्बोदरजनन्यै नमः, त्रीं लज्जायै नमः, त्रीं लतिकायै नमः, त्रीं लीलालज्ञायै नमः, त्रीं लीलायै नमः, त्रीं लीलावत्यै नमः, त्रीं लक्ष्यालक्ष्यै नमः, त्रीं क्षमायै नमः, त्रीं क्षान्त्यै नमः, त्रीं क्षमावत्यै नमः, त्रीं क्षेम्यायै नमः, त्रीं क्षयायै नमः, त्रीं क्षयाकर्यै नमः, त्रीं क्षीरायै नमः, त्रीं क्षीरदायै नमः, त्रीं क्षीरसागरायै नमः, त्रीं क्षीरसागरनिवासिन्यै नमः, त्रीं क्षेमकर्यै नमः, त्रीं शुक्षमायै नमः, त्रीं पद्मायै नमः, त्रीं प्रकृत्यै नमः, त्रीं सत्त्वायै नमः, त्रीं चितशक्त्यै नमः, त्रीं अव्ययायै नमः, त्रीं शुद्धायै नमः, त्रीं परायै नमः, त्रीं अपरायै नमः, त्रीं परमानन्दस्वरूपिण्यै नमः, त्रीं परासिद्ध्यै नमः, त्रीं परास्थानप्रदायिन्यै नमः, त्रीं पीताम्बरायै नमः, त्रीं पीताचारसन्तुष्टायै नमः, त्रीं पीतपुष्पप्रियायै नमः, त्रीं प्रेमायै नमः, त्रीं प्रेमध्यमायै नमः, त्रीं पार्वत्यै नमः, त्रीं पीताम्बरविभूषितायै नमः, त्रीं नित्यशुद्धायै नमः, त्रीं नित्यतृप्तायै नमः, त्रीं निरीक्षणायै नमः, त्रीं ज्ञानशक्त्यै नमः, त्रीं कर्तृशक्त्यै नमः, त्रीं भोक्तृशक्त्यै नमः, त्रीं विभूत्यै नमः, त्रीं विमलायै नमः, त्रीं चलायै नमः, त्रीं अनन्तायै नमः, त्रीं अचलायै नमः, त्रीं वैष्णव्यै नमः, त्रीं अव्यक्तायै नमः, त्रीं व्यक्तायै नमः, त्रीं विश्वानन्दायै नमः, त्रीं बिन्दुचक्रनिवासिन्यै नमः, त्रीं वेदविद्यायै नमः, त्रीं विरूपाक्ष्यै नमः, त्रीं ब्रह्मरूपायै नमः, त्रीं विष्णुरूपायै नमः, त्रीं शिवरूपायै नमः, त्रीं कालभैरवायै नमः, त्रीं ज्ञानज्ञेयायै नमः, त्रीं ज्ञानगम्यायै नमः, त्रीं ज्ञानज्ञेयविकाशिन्यै नमः, त्रीं स्वच्छन्दशक्तिगहनायै नमः, त्रीं सुनिर्मलायै नमः, त्रीं निर्विकल्पायै नमः, त्रीं भारतीयै नमः, त्रीं परायै नमः, त्रीं पश्यन्त्यै नमः, त्रीं मध्यमायै नमः, त्रीं वैखर्यै नमः, त्रीं गूढायै नमः, त्रीं गम्भीरायै नमः, त्रीं विश्वगोपिन्यै नमः, त्रीं भवभ्रान्तिविनाशिन्यै नमः, त्रीं एकायै नमः, त्रीं द्विरूपायै नमः, त्रीं त्रिविधायै नमः, त्रीं असङ्ख्यातायै नमः, त्रीं महाधात्र्यै नमः, त्रीं स्थित्यै नमः, त्रीं वृद्ध्यै नमः, त्रीं सुरेश्वर्यै नमः, त्रीं गत्यै नमः, त्रीं ईश्वर्यै नमः, त्रीं महिमायै नमः, त्रीं श्रुद्ध्यै नमः, त्रीं प्रमोदायै नमः, त्रीं अक्षयायै नमः, त्रीं जनन्यै नमः, त्रीं नित्यायै नमः, त्रीं जयायै नमः, त्रीं शुभायै नमः, त्रीं निर्वाणदायिन्यै नमः, त्रीं शुद्धविद्यायै नमः, त्रीं सिद्धविद्यायै नमः, त्रीं सर्वविद्यायै नमः, त्रीं सर्वभूतमहेश्वर्यै नमः, त्रीं लक्ष्म्यै नमः, त्रीं तुष्ट्यै नमः, त्रीं पुष्ट्यै नमः, त्रीं महाधीरायै नमः, त्रीं महाभैरव्यै नमः, त्रीं शान्तिपूर्णायै नमः, त्रीं नवायै नमः, त्रीं अनुग्रहायै नमः, त्रीं शक्त्यै नमः, त्रीं आद्यायै नमः, त्रीं आद्याशक्त्यै नमः, त्रीं सत्यापह्वायै नमः, त्रीं आह्लादिन्यै नमः, त्रीं अपर्णायै नमः, त्रीं शिवायै नमः, त्रीं आकर्षिण्यै नमः, त्रीं कर्षिण्यै नमः, त्रीं रसायै नमः, त्रीं वसुमत्यै नमः, त्रीं स्थिरायै नमः, त्रीं पूर्णायै नमः, त्रीं पूर्णत्वप्रदायिन्यै नमः, त्रीं सृष्ट्यै नमः, त्रीं ब्रह्माण्डवासिन्यै नमः, त्रीं अनन्तरूपायै नमः, त्रीं अनन्तात्मायै नमः, त्रीं अनन्तस्थायै नमः, त्रीं अनन्तसम्भवायै नमः, त्रीं महाशक्त्यै नमः, त्रीं प्राणशक्त्यै नमः, त्रीं प्राणदात्र्यै नमः, त्रीं श्रुतम्भरायै नमः, त्रीं निखिलायै नमः, त्रीं इच्छाधारायै नमः, त्रीं प्रत्यक्षलक्ष्म्यै नमः, त्रीं सर्वाभिलाषपूर्णकरायै नमः, त्रीं सर्वायै नमः, त्रीं सर्वार्थभाषिण्यै नमः, त्रीं शब्दपूर्वायै नमः, त्रीं पुरातनायै नमः, त्रीं सर्वेच्छापरिपूरितायै नमः, त्रीं सङ्कल्पसिद्धायै नमः, त्रीं साङ्ख्यायै नमः, त्रीं तत्त्वगर्भायै नमः, त्रीं चित्स्वरूपायै नमः, त्रीं त्रिगुणायै नमः, त्रीं त्रिगुणातीतायै नमः, त्रीं गुणगर्वितायै नमः, त्रीं प्रजापत्यै नमः, त्रीं ईश्वर्यै नमः, त्रीं रौद्र्यै नमः, त्रीं कल्पायै नमः, त्रीं त्रिगुणालयायै नमः, त्रीं महामायायै नमः, त्रीं योगमायायै नमः, त्रीं महायोगेश्वरीप्रियायै नमः, त्रीं महास्त्रित्यै नमः, त्रीं विमलायै नमः, त्रीं कृत्यै नमः, त्रीं जयायै नमः, त्रीं प्रकृत्यै नमः, त्रीं भगवन्यायै नमः, त्रीं मायाशक्त्यै नमः, त्रीं साध्व्यै नमः, त्रीं जयावहायै नमः, त्रीं सर्वत्रिशायिन्यै नमः, त्रीं प्रीत्यै नमः, त्रीं विश्वशक्त्यै नमः, त्रीं महाबलायै नमः, त्रीं वरिष्ठायै नमः, त्रीं विजयायै नमः, त्रीं वीरायै नमः, त्रीं जयन्त्यै नमः, त्रीं विजयप्रदायै नमः, त्रीं गुहायै नमः, त्रीं गुणगन्धर्वसेवितायै नमः, त्रीं योगेश्वर्यै नमः, त्रीं योगसिद्धिदायै नमः, त्रीं महायोगेश्वरावृतायै नमः, त्रीं योगायै नमः, त्रीं योगेश्वरप्रियायै नमः, त्रीं सुरायै नमः, त्रीं सुरवरप्रदायै नमः, त्रीं त्रिवर्गम्यै नमः, त्रीं त्रिलोकस्थायै नमः, त्रीं सुतारायै नमः, त्रीं गुह्यविद्यायै नमः, त्रीं यज्ञविद्यायै नमः, त्रीं महाविद्यायै नमः, त्रीं अध्यात्मविद्यायै नमः, त्रीं त्रैवार्तायै नमः, त्रीं गौर्यै नमः, त्रीं वागीश्वर्यै नमः, त्रीं गोप्त्र्यै नमः, त्रीं गायत्र्यै नमः, त्रीं कमलोद्भवायै नमः, त्रीं विश्वम्भरायै नमः, त्रीं विश्वरूपायै नमः, त्रीं विश्वमातायै नमः, त्रीं वसुप्रदायै नमः, त्रीं सिद्ध्यै नमः, त्रीं स्वाहायै नमः, त्रीं स्वधायै नमः, त्रीं स्वस्त्यै नमः, त्रीं सुधायै नमः, त्रीं श्रद्धायै नमः, त्रीं दयायै नमः, त्रीं मत्यै नमः, त्रीं श्रुत्यै नमः, त्रीं ऋतुजायै नमः, त्रीं ऋतुदायै नमः, त्रीं रुद्ध्यायै नमः, त्रीं ऋतुरूपायै नमः, त्रीं ऋतुप्रियायै नमः, त्रीं ह्रियै नमः, त्रीं श्रीविद्यायै नमः, त्रीं प्रभायै नमः, त्रीं भीमायै नमः, त्रीं सरस्वत्यै नमः, त्रीं भोगायै नमः, त्रीं महाभोगायै नमः, त्रीं भोगिन्यै नमः, त्रीं सुवर्णकमलासनायै नमः, त्रीं हिरण्यगर्भायै नमः, त्रीं चन्द्रायै नमः, त्रीं हिरण्मयै नमः, त्रीं ज्योत्स्नायै नमः, त्रीं शोभायै नमः, त्रीं त्रैलोक्यसुन्दर्यै नमः, त्रीं पद्मस्थायै नमः, त्रीं पद्मनिलयायै नमः, त्रीं पद्मालाविभूषितायै नमः, त्रीं पद्मयुग्मधरायै नमः, त्रीं कान्तायै नमः, त्रीं दिव्यभरणभूषितायै नमः, त्रीं विचित्ररत्नमुकुटायै नमः, त्रीं विचित्राम्बरभूषणायै नमः, त्रीं विचित्रमाल्यागन्धाढ्यायै नमः, त्रीं विचित्रायुधवाहनायै नमः, त्रीं महानारायणीयै नमः, त्रीं देव्यै नमः, त्रीं कलायै नमः, त्रीं घोरायै नमः, त्रीं व्योमचारिण्यै नमः, त्रीं ऐन्द्र्यै नमः, त्रीं कामधेनवे नमः, त्रीं कामयोन्यै नमः, त्रीं महाप्रभायै नमः, त्रीं इष्टाकाम्यायै नमः, त्रीं वाराह्यै नमः, त्रीं नारसिंह्यै नमः, त्रीं हतासुरायै नमः, त्रीं पिङ्गळायै नमः, त्रीं कलायै नमः, त्रीं श्यामायै नमः, त्रीं त्रैलोक्यमोहिन्यै नमः, त्रीं महोत्कटायै नमः, त्रीं महारक्तायै नमः, त्रीं महाचण्डायै नमः, त्रीं महासनायै नमः, त्रीं शङ्खिन्यै नमः, त्रीं लेखिन्यै नमः, त्रीं स्वस्थायै नमः, त्रीं लिखिनीयै नमः, त्रीं खेचरेश्वर्यै नमः, त्रीं एकवीरायै नमः, त्रीं कौमार्यै नमः, त्रीं भवमालिन्यै नमः, त्रीं कल्याण्यै नमः, त्रीं कामघुज्ज्वलामुख्यै नमः, त्रीं उत्पलमालिकायै नमः, त्रीं बालिकायै नमः, त्रीं धनदायै नमः, त्रीं अजितायै नमः, त्रीं महामायायै नमः, त्रीं महाकाल्यै नमः, त्रीं शिवानन्दायै नमः, त्रीं धूम्रवेगायै नमः, त्रीं रतिप्रियायै नमः, त्रीं हस्तिनादप्रबोधिन्यै नमः, त्रीं हेममालिन्यै नमः, त्रीं पद्माननायै नमः, त्रीं विन्ध्यवासिन्यै नमः, त्रीं योगनिद्रायै नमः, त्रीं योगरतायै नमः, त्रीं देवख्यै नमः, त्रीं कौशिख्यै नमः, त्रीं कालरात्र्यै नमः, त्रीं सुदुर्जयायै नमः, त्रीं विरूपाक्ष्यै नमः, त्रीं विशालाक्ष्यै नमः, त्रीं भक्तनापरिरक्षिण्यै नमः, त्रीं धरण्यै नमः, त्रीं धरायै नमः, त्रीं रुक्मिण्यै नमः, त्रीं रोहिण्यै नमः, त्रीं सीतायै नमः, त्रीं सत्यभामायै नमः, त्रीं सुरमातायै नमः, त्रीं स्वरोत्तमायै नमः, त्रीं सिद्धिविद्यायै नमः, त्रीं सिद्धायै नमः, त्रीं स्वान्तगर्तायै नमः, त्रीं साधुनामान्तरान्तरूपिण्यै नमः, त्रीं सप्तस्वर्यै नमः, त्रीं शुद्धायै नमः, त्रीं यशस्विन्यै नमः, त्रीं प्रज्ञाधारायै नमः, त्रीं अमिताबुद्धायै नमः, त्रीं धर्मकामार्थमोक्षदायै नमः, त्रीं दारिद्र्यदुःखशमन्यै नमः, त्रीं घोरदुर्गतिनाशिन्यै नमः, त्रीं भक्तार्तिशमन्यै नमः, त्रीं ब्रह्मचर्यपरागत्यै नमः, त्रीं दीक्षायै नमः, त्रीं वीक्षायै नमः, त्रीं समीक्षायै नमः, त्रीं दीप्त्यै नमः, त्रीं तापिन्यै नमः, त्रीं ताण्डवप्रियायै नमः, त्रीं राज्ञ्यै नमः, त्रीं तापिन्यै नमः, त्रीं बिन्दुमालिन्यै नमः, त्रीं क्षीरधारायै नमः, त्रीं दहनाश्रयायै नमः, त्रीं मातृकायै नमः, त्रीं माधव्यै नमः, त्रीं उच्यायै नमः, त्रीं मोक्षलक्ष्म्यै नमः, त्रीं महालक्ष्म्यै नमः, त्रीं सुभद्रायै नमः, त्रीं सर्वमङ्गलायै नमः, त्रीं श्वेतायै नमः, त्रीं सुशुल्कवसनायै नमः, त्रीं शुक्लमाल्यानुलेपनायै नमः, त्रीं कामदायै नमः, त्रीं कामकामिन्यै नमः, त्रीं आदायै नमः, त्रीं पुष्करिण्यै नमः, त्रीं पुण्यायै नमः, त्रीं देव्यै नमः, त्रीं पूर्णचन्द्राभायै नमः, त्रीं उपवनवासिन्यै नमः, त्रीं चण्डायै नमः, त्रीं प्रचण्डायै नमः, त्रीं प्रचण्डचण्डिकायै नमः, त्रीं प्रत्यङ्गगिरायै नमः, त्रीं भयनाशिन्यै नमः, त्रीं मेघरवायै नमः, त्रीं धन्येश्वर्यै नमः, त्रीं रत्नदायै नमः, त्रीं इडायै नमः, त्रीं पिङ्गळायै नमः, त्रीं सुषुम्नायै नमः, त्रीं शान्तिकर्यै नमः, त्रीं वज्रकौमार्यै नमः, त्रीं सुरथायै नमः, त्रीं कामचारायै नमः, त्रीं सिद्धचरणासेवितायै नमः, त्रीं क्रीं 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 नामधारिण्यै नमः, त्रीं कमलाशक्तिबीजायै नमः, त्रीं पाशाङ्कुशविभूषितायै नमः, त्रीं श्रीं श्रीं कारामहाविद्यायै नमः, त्रीं श्रद्धायै नमः, त्रीं श्रद्धावत्यै नमः, त्रीं ॐ ऐं क्लीं ह्रीं श्रीं परायै नमः, त्रीं क्लीङ्कार्यै नमः, त्रीं परमायै नमः, त्रीं कलायै नमः, त्रीं सर्वप्रियङ्कर्यै नमः, त्रीं सर्वसौख्यप्रदायिन्यै नमः, त्रीं सर्वानन्दप्रदायै नमः, त्रीं ब्रह्मास्त्रप्रदायिन्यै नमः, त्रीं ब्रह्मज्ञानप्रदायिन्यै नमः, त्रीं मनोवाञ्छितदात्र्यै नमः, त्रीं पद्मनेत्रायै नमः, त्रीं सुनेत्रायै नमः, त्रीं तवर्गायै नमः, त्रीं नवदुर्गायै नमः, त्रीं नित्यरूपायै नमः, त्रीं स्तम्भिन्यै नमः, त्रीं मोहिन्यै नमः, त्रीं वशङ्कर्यै नमः, त्रीं उच्चाडिन्यै नमः, त्रीं उन्मादिन्यै नमः, त्रीं आकर्षिण्यै नमः, त्रीं अणिमायै नमः, त्रीं लघिमायै नमः, त्रीं सिद्धायै नमः, त्रीं मोक्षप्रदायै नमः, त्रीं नित्यायै नमः, त्रीं नित्यानन्दप्रदायिन्यै नमः, त्रीं प्रथमायै नमः, त्रीं द्वितीयायै नमः, त्रीं तृतीयायै नमः, त्रीं चतुर्थिकायै नमः, त्रीं पञ्चम्यै नमः, त्रीं षष्ठ्यै नमः, त्रीं सप्तम्यै नमः, त्रीं अष्टम्यै नमः, त्रीं नवम्यै नमः, त्रीं दशम्यै नमः, त्रीं एकादशम्यै नमः, त्रीं द्वादश्यै नमः, त्रीं त्रयोदश्यै नमः, त्रीं चतुर्दश्यै नमः, त्रीं पूर्णिमायै नमः, त्रीं अमावस्यायै नमः, त्रीं पूर्वायै नमः, त्रीं पश्चिमायै नमः, त्रीं उत्तरायै नमः, त्रीं दक्षिणायै नमः, त्रीं महालक्ष्म्यै नमः, त्रीं रसनायै नमः, त्रीं प्राणचारिण्यै नमः, त्रीं विरञ्चिमातायै नमः, त्रीं वीर्यायै नमः, त्रीं सुरेन्द्रनमितायै नमः, त्रीं सत्यै नमः, त्रीं सर्वानन्दायै नमः, त्रीं महानन्दायै नमः, त्रीं सीनिवाल्यै नमः, त्रीं कुह्यै नमः, त्रीं राकायै नमः, त्रीं अमायै नमः, त्रीं वास्तुदेवतायै नमः, त्रीं विश्वकर्मायै नमः, त्रीं वज्रहस्तायै नमः, त्रीं मणिभूषणायै नमः, त्रीं राजश्रीरूपसहितायै नमः, त्रीं राजराजेश्वर्यै नमः, त्रीं श्रीब्रह्मवन्दितायै नमः, त्रीं श्रीजयदायै नमः, त्रीं धनर्लक्ष्म्यै नमः, त्रीं परक्रोधनिवारिण्यै नमः, त्रीं विषापहायै नमः, त्रीं रक्ष्यायै नमः, त्रीं अदितिदेव्यै नमः, त्रीं गोमयक्षीरायै नमः, त्रीं पूर्णचन्द्रार्कविष्टरायै नमः, त्रीं निर्वृत्यै नमः, त्रीं मरीच्यै नमः, त्रीं ज्वालिन्यै नमः, त्रीं धूम्रायै नमः, त्रीं हव्यवाहायै नमः, त्रीं कालिन्द्यै नमः, त्रीं ज्वलनोज्ज्वलायै नमः, त्रीं प्रचण्डायै नमः, त्रीं दीप्तायै नमः, त्रीं वैद्युत्यै नमः, त्रीं रिपुहर्यै नमः, त्रीं मानस्यै नमः, त्रीं ब्रह्मसंहितायै नमः, त्रीं ऐन्द्रव्यै नमः, त्रीं बिन्दुमत्यै नमः, त्रीं नित्यकामकरिषिण्यै नमः, त्रीं वज्रदण्डायै नमः, त्रीं मायायै नमः, त्रीं मानिन्यै नमः, त्रीं मङ्गलायै नमः, त्रीं महामण्डलेश्वर्यै नमः, त्रीं सर्वार्थसाधनकर्यै नमः, त्रीं कमलाक्ष्यै नमः, त्रीं काञ्चनमालायै नमः, त्रीं मधुमत्यै नमः, त्रीं शिवायै नमः, त्रीं मूलप्रकृत्यै नमः, त्रीं ईशान्यै नमः, त्रीं योगमातायै नमः, त्रीं मनोजवायै नमः, त्रीं धर्मोदयायै नमः, त्रीं भानुमत्यै नमः, त्रीं धुरन्धरायै नमः, त्रीं सुकुमारायै नमः, त्रीं सौम्यमुख्यै नमः, त्रीं सर्वशास्त्रासुधारिण्यै नमः, त्रीं यमुनायै नमः, त्रीं चन्द्रभागायै नमः, त्रीं सरस्वत्यै नमः, त्रीं तिलोत्मायै नमः, त्रीं उर्वश्यै नमः, त्रीं बिम्बोष्ट्यै नमः, त्रीं चारुहासिन्यै नमः, त्रीं दष्टाषट्फलप्रदायै नमः, त्रीं षडङ्गायै नमः, त्रीं षट्चक्रनिवासिन्यै नमः, त्रीं षड्ग्रान्थियुक्तायै नमः, त्रीं षोढायै नमः, त्रीं षण्मुखमातायै नमः, त्रीं षडात्मिकायै नमः, त्रीं षडङ्गदेव्यै नमः, त्रीं षडङ्गप्रकृतिर्वर्ष्यै नमः, त्रीं षडाननायै नमः, त्रीं षडरसायै नमः, त्रीं षडङ्गवादायै नमः, त्रीं षोडश्यै नमः, त्रीं षोडान्यासस्वरूपिण्यै नमः, त्रीं षट्चक्रभेदनकर्यै नमः, त्रीं षट्चक्रस्थस्वरूपिण्यै नमः, त्रीं षोडशकलारूपायै नमः, त्रीं अशेषसुखसौभाग्यप्रियायै नमः, त्रीं योनिरुत्तमायै नमः, त्रीं सर्वोत्कृष्टायै नमः, त्रीं सर्वमयै नमः, त्रीं सम्प्रधानेश्वरेश्वर्यै नमः, त्रीं विष्णुवक्षस्थलगतायै नमः, त्रीं परमुच्यतायै नमः, त्रीं क्लीं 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 रूपायै नमः, त्रीं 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 रूपायै नमः, त्रीं स्त्रीं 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 रूपायै नमः, त्रीं ऐं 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 रूपायै नमः, त्रीं ह्रीं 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 रूपायै नमः, त्रीं हुं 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 रूपायै नमः, त्रीं हसै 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 रूपायै नमः, त्रीं धुं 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 रूपायै नमः, त्रीं ह्लीं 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 रूपायै नमः, त्रीं हसौ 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 रूपायै नमः, त्रीं षण्मुखमात्रे नमः, त्रीं षडाननारसिंहत्र्यै नमः, त्रीं काल्यै नमः, त्रीं तारायै नमः, त्रीं ललितायै नमः, त्रीं भुवनेश्वर्यै नमः, त्रीं चिन्नमस्तायै नमः, त्रीं त्रिपुरभैरव्यै नमः, त्रीं धूमावत्यै नमः, त्रीं बगलायै नमः, त्रीं मातङ्ग्यै नमः, त्रीं कमलायै नमः, त्रीं शीतलायै नमः, त्रीं ज्योतिष्मत्यै नमः, त्रीं रास्यै नमः, त्रीं नक्षत्र्यै नमः, त्रीं षोडशकलायै नमः, त्रीं चतुष्षष्टिकलायै नमः, त्रीं विष्णुकलायै नमः, त्रीं चन्द्रकलायै नमः, त्रीं सूर्यकलायै नमः, त्रीं अग्निकलायै नमः, त्रीं सदाशिवकलायै नमः, त्रीं विश्वमोहिन्यै नमः, त्रीं आत्ममन्त्रतन्त्रयन्त्रप्रकाशिन्यै नमः, त्रीं परमन्त्रतन्त्रयन्त्रविदारिण्यै नमः, त्रीं हृदयकमलस्थायै नमः, त्रीं आद्यारचारायै नमः, त्रीं महाकालायै नमः, त्रीं जृम्भिण्यै नमः, त्रीं अप्सरायै नमः, त्रीं विश्वसुन्दर्यै नमः, त्रीं विश्वमुख्यै नमः, त्रीं सर्वतोमुख्यै नमः, त्रीं कमलजायै नमः, त्रीं कमलाक्ष्यै नमः, त्रीं गुरवे नमः, त्रीं गुरुरूपायै नमः, त्रीं गुरुसेव्यायै नमः, त्रीं गुरुवरदानप्रदायिन्यै नमः, त्रीं गुरुसन्तुष्ट्यायै नमः, त्रीं परमगुरवे नमः, त्रीं परमेष्ठिगुरवे नमः, त्रीं परात्परगुरवे नमः, त्रीं परमतत्त्वाय नमः, त्रीं भूतनाथजनन्यै नमः, त्रीं भूतनाथसेवितायै नमः, त्रीं भूतनाथप्रियायै नमः, त्रीं भूतनाथप्राणेश्वर्यै नमः, त्रीं भूतनाथसेवितायै नमः, त्रीं भूतनाथप्रपूजितायै नमः, त्रीं भूतनाथशत्रुसंहारिण्यै नमः, त्रीं भूतनाथायै नमः, त्रीं प्रत्यक्षभूतनाथायै नमः, त्रीं भूतनाथसंयुक्तायै नमः। त्रीं भूतनाथ आनन्दप्रदायिन्यै नमः। त्रीं सच्चिदानन्दायै नमः। त्रीं निखिलेश्वरायै नमः। त्रीं निखिलेश्वरपूजितायै नमः। त्रीं निखिलेश्वरवन्दितायै नमः। त्रीं निखिलेश्वरहृदयसंस्थितायै नमः। त्रीं शङ्कराचार्यसिद्धिप्रदायिन्यै नमः। त्रीं रामकृष्णपूजितायै नमः। त्रीं विवेकानन्दप्रदायिन्यै नमः। त्रीं योगानन्दप्रदायिन्यै नमः। त्रीं सायिरूपिण्यै नमः। त्रीं सिद्धाश्रमनिवासिन्यै नमः। त्रीं सिद्धाश्रमायै नमः। त्रीं नीलपताकायै नमः। त्रीं नीलपर्वतवासिन्यै नमः। त्रीं हिमाञ्चलसंस्थितायै नमः। त्रीं तन्त्रात्मिकायै नमः। त्रीं तन्त्रायै नमः। त्रीं तन्त्रस्वरूपिण्यै नमः। त्रीं तन्त्रसम्भवायै नमः। त्रीं सर्वतन्त्रम्यै नमः। त्रीं तन्त्रमन्त्रयन्त्रजनन्यै नमः। त्रीं तन्त्रसिद्धिदायै नमः। त्रीं मन्त्रसिद्धिदायै नमः। त्रीं यन्त्रसिद्धिदायै नमः। त्रीं सर्वमन्त्रस्वरूपिण्यै नमः। त्रीं सर्वयन्त्रस्वरूपिण्यै नमः। त्रीं तन्त्रनिलयायै नमः। त्रीं तन्त्रप्रकाशिन्यै नमः। त्रीं तान्त्रोक्तपूजनसन्तुष्टायै नमः। त्रीं कन्यायै नमः। त्रीं कुमार्यै नमः। त्रीं युवत्यै नमः। त्रीं प्रौढायै नमः। त्रीं वृद्धायै नमः। त्रीं कामप्रदायिन्यै नमः। त्रीं अन्नदायै नमः। त्रीं धनदायै नमः। त्रीं सुखदायै नमः। त्रीं जयदायै नमः। त्रीं रसदायै नमः। त्रीं मोहदायै नमः। त्रीं श्रुद्धिदायै नमः। त्रीं सिद्धिदायै नमः। त्रीं वृद्धिदायै नमः। त्रीं शुद्धिदायै नमः। त्रीं मुक्तिदायै नमः। त्रीं भुक्तिदायै नमः। त्रीं मोक्षदायै नमः। त्रीं बुद्धिदायै नमः। त्रीं ज्ञानदायै नमः। त्रीं कान्तिदायै नमः। त्रीं रसप्रदायिन्यै नमः। त्रीं आनन्दप्रदायिन्यै नमः। त्रीं कामरूपधारिण्यै नमः। त्रीं कामरूपचारिण्यै नमः। त्रीं कामिन्यै नमः। त्रीं कान्तायै नमः। त्रीं कान्तापूजनसन्तुष्टायै नमः। त्रीं उमानन्दप्रियायै नमः। त्रीं उमानन्दपूज्यायै नमः। त्रीं उमानन्दसन्तुष्टायै नमः। त्रीं नीलपर्वतायै नमः। त्रीं ब्रह्मपुत्रसेवितायै नमः। त्रीं प्रत्यक्षब्रह्मपुत्रायै नमः। त्रीं प्रत्यक्षमात्रे नमः। इति कामाख्या सहस्रनामावली सम्पूर्णम्।